श्रीमत्यै गोदायै नमः श्रीमते रामानुजाय नमः श्रीमते निगमान्त महादेशिकाय नमः श्रीमते श्रीरंगरामानुज महादेशिकाय नमः श्रीमते श्रीवराह महादेशिकाय नमः श्री विष्णु चित्त कुलनंदन कल्पवल्ली श्रीरंगराज हरिचंदन योग दृश्या साक्षात् क्षमां करुणया कमलामिवान्यां गोधामनन्य शरणं प्रपद्ये। नमः सर्वेभ्यः। शुभकृत वर्षीय तिरुपाय उपन्यासः संस्कृत भाषायां क्रियते। एतावत् पर्यन्तं उपोद्घातं दृष्टम् अस्माभिः। तदनन्तरं गोदादेव्याः स्तुतित्रयं तनियन् इति व्यवह्रियते। स्तुतित्रयस्य अर्थमपि वयं दृष्टवन्तः। एका स्तुतिः द्राविडभाषायाम्, अपरं अन्यद्वयं संस्कृतभाषायां वर्तते। सन्ति बहवः विशेषाः तिरुप्पावैप्रबन्धस्य, एवं गोदादेव्याः यावच्छक्यं तदेव अत्र निवेद्यते। अस्माकं पूर्वाचार्याः तिरुप्पावै प्रबन्धस्य व्याख्यानानि बहूनि कृतवन्तः। वेदस्य सारभूत इव भासमानस्य प्रबन्धस्य पठने पाठने उपन्यासकरणे एव कालं यापितवन्तः, कालक्षेपं कृतवन्तः। यतोहि तावत् सन्ति, तावदस्ति अस्मिन् प्रबन्धे। विशिष्टाद्वैततत्त्वानि यानि सन्ति, मुख्य अंशाः ये सन्ति, तान् संक्षेपरूपेण गोदादेवी अस्माकं कृते एतेन प्रबन्धेन बोधयति। तत्र नामसङ्कीर्तनस्य बहु प्रशंसां करोति। चतुर्दशस्थलेषु नामसङ्कीर्तनं करणीयं, कर्तव्यं, कुरु इति वदति गोदादेवी। பார்க்கடலில் பையத்துயின்ற பரமநடி பாடி, ஓங்கி உலகளந்த உத்தமன் பேர் பாடி, பாடி பாடி இத்யுக்தே நாம சங்கீர்த்தனம் கிருத்வா இத்யர்த்தஹ। ஏவம் சதுஷு ஸ்தலேஷு போற்றி போற்றி இத்யபி வததி। போற்றி இத்யுக்தே நமஹ நமஹ இதி। அனந்தரம் गोदादेव्याः एवकारसीमाटि इति द्राविडभाषायां उच्यते। एवकार इत्युक्ते अवधारणार्थं, द्राविडभाषायां ए इति भवति। यथा नारायणने नमके परेतर्वान् इति तत्र तत्र एकारस्य अथवा संस्कृतभाषायाम् एवकारस्य प्रयोगं करोति गोदादेवी। अनन्तरं ये च शब्दाः तया प्रयुक्ताः तेषामपि बहवः विशेषाः सन्ति। अनन्तरं यथा विस्तररूपेण उपन्यासः क्रियते तदा अनुभविष्यामः, इदानीं संक्षेपरूपेण एव उपन्यासः भवति भविष्यति।
त्रिंशत् पद्य भूते त्रिपावै प्रबन्धे अद्य प्रथमपद्यस्य अर्थं पश्यामः शृणुमः। मार्गै तिङ्गल् इति आरभ्यते गोदादेव्या। मार्गै इत्युक्ते मार्गशीर्ष मासः। मासानां मार्गशीर्षोऽहम् इति खलु उक्तवान् कृष्णः श्रीमद्भगवद्गीतायाम्। अस्ति मुख्यत्वं मार्गशीर्षकमासस्य। मार्गशीर्षमासः तावत् देवानाम् उषःकाल इव भाव्यते। उत्तरायणस्य पूर्वमेव भवति मार्गशीर्षमासः। स एव उषःकालः, स एव प्रभातम् अस्माकं भगवद्भक्तिं प्राप्तुं। भावः ईदृशः वर्तते, वयं गुणत्रयेण बन्धनम् अनुभूय तमसि एव अज्ञाने एव वर्तामहे। यदा आचार्यप्राप्तिः भवति स एव कालः अस्माकं प्रभातम्, उषःकालः। अनन्तरं ज्ञानं प्राप्य उपायस्य अनुष्ठानं कृत्वा भगवन्तं प्राप्स्यामहे इति भावः, प्राप्स्यामः इति भावः। एतत् सर्वमपि स्वारस्यरूपेण निवेदयति गोदादेवी। आज्ञारूपेण यदि किञ्चित् भवति, सत्यं वद, धर्मं चर इति एवं रीत्या भवति चेत् मनुष्याः न शृण्वन्ति। वयम् अथवा अस्माकं श्रवणे इष्टं न भवति। तर्हि यत्किमपि वक्तव्यं तत् स्वारस्यरूपेण उच्यते चेत् तस्य श्रोतारः भवेयुः। तदेव तमेव अथवा तामेव रीतिम् अनुसृत्य गोदादेवी इदानीं तस्याः प्रबन्धम् आरभते, मार्गै तिङ्गल् इति। पद्यं तावत् पठामि, श्रावयामि। मार्गै तिङ्गल् मदिनिरैन्द நன்னாளால் நீராடப் போதுவீர் போதுமினோ நேரிகையீர் சீர்மல்குமாய்ப்பாடி செல்வச் சிறுமீர்கால் கூர்வேல் குடுந்துயிலன் நந்தகோபன் குமரன் ஏரார்ந்த கண்ணீர் யசோத இளம் சிங்கம் கார்மேனி செங்கன் கதிர்மதியம் போல் முகத்தான் நாராயணனே நமக்கே வரிதருவான் பாரோர் புகழ படிந்தேலோர் என்பாவாய் மார்கழி திங்கள் மதி நிறைந்த நன்னாளால் நீராடப் போதுவீர் போதுமினோ நேருகீர் சீர் மல்குமாய்ப்பாடி செல்வச் சிறுமீர்கால் கூர்தேல் குடுந்துயிலன் நந்தகோபன் குமரன் ஏராந்த கண்ணி யசோத இளம் சிங்கம் கார்மேனி செங்கன் கதிர்மதியம் போல் முகத்தான் நாராயணனே நமக்கே பரைதருவான் பாரோ புகழ படிந்தேலோ ரெம்பாவாய் ஏலோ ரெம்பாவாய் ஏல் ஓர் எம்பாவாய் ஏலோ ரெம்பாவாய் ஏதத் பதத்திரயம் प्रायेण सर्वेषु पद्येषु वर्तते। एलोरेम्बावाय् इत्यनेन आहूय ये बालाः तत्र आसन् ताः आहूय एवं जानीथ एम् पावाय्। पावाय् इत्युक्ते व्रतविशेषम् इति वदन्ति आचार्याः, अथवा तत्पदं साक्षात् लक्ष्मीं बोधयति इत्यपि
वदन्ति आचार्यः तत्र यद्यपि एलोरेम्बावा इति पदत्रयं ये बालिकाः तत्र व्रतम् अनुष्ठितवन्तः ताः प्रति आह्वानम् अपि च बोधनाय इति अर्थः सङ्गच्छते। व्रतानुष्ठानेन द्वारा कृष्णं प्राप्स्यामः इति निश्चयित्वा गोपकन्याः यदा प्रवर्तन्ते गोदादेवी गोपकन्या भूत्वा व्रतस्य अंशाः के सन्ति, व्रतं कथं वा नेतव्यं, भगवतः प्रभावं, अर्थपञ्चकम् इति उच्यते अस्मन्मते, अर्थपञ्चकम् इति प्राप्यभूतब्रह्मणः भगवतः स्वरूपादयः इति आदौ, अनन्तरं प्राप्तारः जीवात्मनः अथवा जीवात्मनां स्वरूपादिकं, तदनन्तरं तृतीयं भवति उपायः, केन उपायेन भगवन्तं वयं प्राप्स्यामः, तदनन्तरं प्रापणफलं किं, तदनन्तरं विरोधी इति भवति खलु, यत् अस्मान् निवारयति, वयं फलप्रापणे अशक्ताः भूत्वा दूरे तिष्ठामः खलु, केन विरोधिना इति वक्तुं शक्यते। एतत् पञ्च मिलित्वा अर्थपञ्चकम्, एते अर्थाः पञ्च अर्थाः मिलित्वा अर्थपञ्चकम् इति व्यवह्रियते। अर्थपञ्चकस्यापि निवेदनं भवति तिरुपावि निबन्धे। अत्र पूर्वोक्तरीत्या मार्गै तिङ्गल् इत्युक्ते मार्गशीर्षमासे मासे व्रतस्य अनुष्ठाने एषः कालः बहु उत्तमः इति भावः। इदानीं प्रतिपदार्थं पश्यामः। नेरियीर् इति सम्बोधनपदं, नेरियीर् इत्युक्ते रमणीय अथवा सुन्दर आभरणयुक्ताः बालिकाः, नेरियीर् सीर्मल्गुम् ऐपाडि, सीर्मल्गुम् इत्युक्ते समृद्धियुक्त समृद्धिभूत समृद्ध इत्यपि एतत् देशविशेषं भवति। ऐपाडि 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 तस्य प्रदेशस्य नाम, तच्च ऐपाडिक्षेत्रं ऐश्वर्ययुक्तम् आसीत्, तदेव वदति सूचयति सीर्मल्गम् ऐपाडि செல்வச்சிறுமீர்கால், செல்வச்சிறுமீர்கால், செல்வம் தனம்,
सिरुमीर्गाल बालिकाः किं वा धनम् आसीत् तेषां भगवत्सम्बन्धः एव तेषां प्रधानं धनं यतोहि कृष्णावतारसमये ताः तत्र भूत्वा कृष्णमेव अनुभवितुं योग्याः आसन् अत एव सेल्वच्चिरुमीर्गाल् इति आहूय मार्गैतिङ्गल् निरैन्द नन्नाल् एतद्दिनं सुदिनं यतोहि मासानां श्रेष्ठभूतमार्गशीर्षमासे मदिनिरैन्द नन्नालाल् पूर्णिमा अद्य वर्तते मदि इत्युक्ते चन्द्रः मति इत्युक्ते अस्माकं बुद्धिरपि यदा भगवच्चिन्तना वर्तते यदा भगवन्तं प्राप्तुं मतिः वर्तते तदेव दिनं सुदिनं खलु मदिनिरैन्द नन्नाला अस्मिन् सुदिने पारोर्पुगळ पार् पार् इत्युक्ते विश्वं पारोर्पुगळ पारोर् लोकाः ये जनाः अस्मिन् लोके सन्ति ते पुगळ यदा ते श्लाघन्ते तथा यथा ते अस्मान् कीर्तनं कुर्वन्ति श्लाघार्हाः वयं भवेम इति भावः पारोर् पुगळ पडिन्दु पडिन्दु अस्मिन् व्रते निष्ठाः सन् सन्तः सत्यः नीराडपोदुवीर् पडिन्दु नीराडपोदुवीर् नीराड इत्युक्ते स्नानं कर्तुं व्रतस्य आरम्भसमये शुद्धिः अपेक्षते तदर्थं स्नानं कर्तव्यं तच्च स्नानं बाह्यमपि भवति अन्तरमपि भवति शुद्धिस्तावत् बहिरपि भवितव्या अन्तरपि भवितव्या नैर्मल्यं तावत् नीराडपोदुवीर् शुद्धाः वयं भविष्यामः पोदुमिनो पोदुमिनो इत्युक्ते आगच्छन्तु निर्गच्छन्तु वयं गृहं त्यक्त्वा इदानीं व्रतस्य कृते गच्छामः कुत्र गच्छामः कूर्वेल् कोडुन्दोयिलन् नन्दगोपन् कुमरन् कूर्वेल् कूर्वेल् नन्दगोपः कृष्णस्य पिता सर्वदा तस्य हस्ते आयुधविशेषं धृतवान् कुन्त इति उच्यते कुन्त इति उच्यते तच्च आयुधं कोडुं तोयिलं कोडुं तोयिलम् इत्युक्ते कोपी भूत्वा ये विघ्नाः सन्ति ये वैरिणः सन्ति तान् मारयितुं कोपयुक्तः भूत्वा वर्तमानः नन्दगोपः नन्दगोपन् नन्दगोपस्य कुमरन् कुमरन् बालः कृष्णः
एवं सः एरार्न्दकन्नी यशोद इलं सिंहं नन्दकोपस्य बालः एवं यशोदायाः अपि पुत्रः खलु तदेव उच्यते एरार्न्दकन्नी यशोद इलं सिंहं एरार्न्दकन्नी यशोदादेव्याः नयने सुंदरे मीनाक्षी कामाक्षी इति उच्यते खलु तद्वत् सुंदर नयने आस्ताम् यशोदादेव्याः तस्याः इलं सिंहं सिंह दिंभ इव सिंह शिशुरिव कार्मेनि सिंगन् भगवतः दिव्यमंगल विग्रह अंगीक्रियते अस्मन्मते स्वरूपं वर्तते अनन्तरं स्वभावः वर्तते गुणाः सन्ति तदनन्तरं दिव्यमङ्गलविग्रहः अपि भगवतः अस्ति यदि विग्रहरूपं वर्तते तर्हि तस्य किं वा रूपं रूपम् इत्युक्ते कलर् कलर् इति व्यवह्रियते खलु निरं तच्च किं कार्मेनी नीलम् इति उच्यते तच्च अन्धकारवत् ब्लैक् इति उच्यते तच्च रूपं भगवतः कार्मेनी यथा मेघाः जलं पीत्वा वृष्टिं प्रदातुं सिद्धाः सन्ति तथा भगवतः वर्णः यत् मेघानां रूपं तद्वत् भगवतः इति अर्थः इलं सिंहं कार्मेनि चेंगन् कार्मदियं कदिर्मदियं पोल् मुखत्तां सिंगन् कदिर्मदियं पोल् मुखत्तां नयनं तावत् पुण्डरीकवत् नयनं तावत् पुण्डरीकवत् बहु शोभते नयने शोभेते भगवतः अपि च कदिर्मदियं पोल् मुखत्तां तस्य मुखं सूर्यचन्द्रयोः एकत्र एकस्मिन् समये मिलित्वा यथा भासः वर्तते तद्वत् भासमानं मुखं भगवतः कृष्णस्य तं च कृष्णं गच्छामः तस्य गृहं प्रति गच्छामः तं च प्राप्स्यामः किमर्थं कृष्णप्रापणं नारायणने नमके परितवान् एष नारायणः यः नारायणः स एव कृष्णो भूत्वा अत्र अस्माकं मध्ये आगतः नारायणने कृष्ण एव नारायण एव नमके अस्माकं कृते अस्माकमेव परैतरुवान् परै इत्यपि पदं बहुत्र अत्र आयाति पद्येषु परै इति पदस्य अर्थद्वयं वक्तुं शक्यते एकः भवति वाद्यविशेषः चर्मणा यत् वाद्यविशेषः क्रियते तालरूपेण तद् वाद्यते
तत् एकं किन्तु परै इति कैङ्कर्यं कैङ्कर्याख्यफलं हि परै इति शब्देन सूच्यते। नमक्के परै तरुवान् स एव ददाति परमपुरुषार्थः मोक्षः इति खलु। स च मोक्षः श्रीवैकुण्ठप्राप्तिः। श्रीवैकुण्ठं गत्वा किमपि तत्र दोषाः नैव भवन्ति। ये श्रीवैकुण्ठलोकं प्राप्नुवन्ति निर्मलाः भूत्वा तत्र प्रविशन्ति तैः अनघकैङ्कर्यं क्रियते। श्रीवैकुण्ठलोकस्तावत् भगवतः विष्णोः नारायणस्य तत्र गमनं तु तस्य अधीनं भवति। यदा सः प्रीतः भवति तदैव अस्माभिः तत्र गन्तुं शक्यते। अत एव तं च कृष्णं प्राप्स्यामः एतेन व्रतेन अनेन व्रतेन वयं कृष्णं प्राप्स्यामः। उत्तिष्ठ सज्जी भव इति भावः। तत्र स्वापदेशम् इति वर्तते। स्वापदेश इति यत् सम्प्रदायरीत्या ये अर्थाः सन्ति तेषां कथनम् अस्मिन् पद्ये अर्थपञ्चकम् उक्तं भवति। अनन्तरं नीराट्टं स्नानं तावत् भगवत्कैङ्कर्यं ब्रह्म अनुभवः इति। सिरिमीर्गाल् इत्युक्ते ये प्रपत्याख्यमार्गं स्वीकर्तुं योग्याः शुद्धभूताः इत्यपि वक्तुं शक्यते। नन्दगोपयशोदशब्दौ आचार्यपरौ। आचार्येन विना वयं भगवन्तं न प्राप्स्यामः। प्राप्तुम् अशक्यः सः आचार्यसम्बन्धं विना। नन्दगोपयशोदे आचार्यभूते इति नारायणे नारायणः परब्रह्म परतत्वं स एव तच्च प्रबोध्य तस्य प्रापणमेव परमपुरुषार्थः। तं च पुरुषार्थं तं च परमपुरुषार्थं स एव ददाति मोक्षप्रदः नारायण एव इति जानीथ इति भावः। यदा वयं तादृशाः भवेम तर्हि लोकाः अस्माकं प्रशंसन्ति इति भावः। पारोरुपकय पडिन्देलु अत्र वयं विरमाम। पूर्वोक्तरीत्या सन्ति बहवः अर्थाः किन्तु यथा अवकाशं यथा समयं वयं निवेदनम् अर्थानां यत् गोदादेवी अनुगृह्णाति तान् च पश्यामः इत्युक्त्वा विरमामि। अनन्तरं द्वितीयपद्यस्य अर्थं पश्यामः। श्रीमत्यै गोदायै नमः। श्रीमते रामानुजाय नमः। श्रीमते निगमान्तमहादेशिकाय नमः।